देवि सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवि सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवि सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु वेद्यारूपेण संस्थिता
Namastatsyai, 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 Namo Namaha. Ya Devi Sarva Bhuteshu, Vidya Rupena Samsthita. Namastatsyai, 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 Namo Namaha. Ya Devi Sarva Bhuteshu, Vidya Rupena Samsthita. Namastatsyai, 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 Namo Namaha. Devi Sarva Bhuteshu Vidya Rupena Samsthita Namastatsyai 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 Namo Namaha Ya Devi Sarva Bhuteshu Vidya Rupena Samsthita Namastatsyai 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 Namo Namaha Ya Devi Sarva Bhuteshu Vidya Rupena Samsthita Namastatsyai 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 Namo Namaha Ya Devi Sarva Bhuteshu Vidya Rupena Samsthita Namastatsyai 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 Namo Namaha Devi Sarva Bhuteshu Vidya Rupena Samsthita Namastatsyai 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 Namo Namaha Ya Devi Sarva Bhuteshu Vidya Rupena Samsthita Namastatsyai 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 Namo Namaha Ya Devi Sarva Bhuteshu Vidya Rupena Samsthita Namastatsyai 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 Namo Namaha Ya Devi Sarva Bhuteshu Vidya Rupena Samsthita Namastatsyai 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 Namo Namaha Devi Sarva Bhuteshu Vidya Rupena Samsthita Namastatsyai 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 Namo Namaha Ya Devi Sarva Bhuteshu Vidya Rupena Samsthita Namastatsyai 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 Namo Namaha Ya Devi Sarva Bhuteshu Vidya Rupena Samsthita Namastatsyai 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 Namo Namaha
या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। Thank you.
देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता
Namastatsyai, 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 namo namaha. Ya devi sarva bhuteshu, vidya rupena samsthita. Namastatsyai, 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 namo namaha. Ya devi sarva bhuteshu, vidya rupena samsthita. Namastatsyai, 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 namo namaha. Devi sarva bhuteshu vidyarupena samsthita namastatsyai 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 namo namaha ya devi sarva bhuteshu vidyarupena samsthita namastatsyai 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 namo namaha Ya devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha Ya devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha Devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha ya devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha Ya devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha Ya devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha Devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha ya devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha Ya devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha Ya devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha
देवि सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवि सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवि सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवि सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवि सर्वभूतेषु वेद्यारूपेण संस्थिता
Namastatsyai, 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 namo namaha. Ya devi sarva bhuteshu, vidya rupena samsthita. Namastatsyai, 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 namo namaha. Ya devi sarva bhuteshu, vidya rupena samsthita. Namastatsyai, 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 namo namaha. Devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha ya devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha Ya devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha Ya devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha Devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha ya devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha Ya devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha Ya devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha Devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha ya devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha Ya devi sarva bhuteshu vidya rupena samsthita namastatsyai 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 namo namaha Ya devi sarva bhuteshu
विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः।
सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण
संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः
सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूप
रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमस्तस्यै
नमस्तस्यै नमो नमः। देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वेद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो।